प्रणाम. ब्रह्मविद्या चिंतन ग्रुपच्या माध्यमातून आपण दररोज 2 श्लोकांचे उच्चारण करण्याचा अल्पसा प्रयत्न करीत असतो. चला तर मग आज आपण अध्याय पहिला श्लोक नंबर 11वा आणि 12वा या 2 श्लोकांचे उच्चारण करूया. अयनेषु च सर्वेषु अयनेषु च सर्वेषु यथा भागमवस्थितः यथा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि भवन्तः सर्व एव हि अयनेषु च सर्वेषु यथा भागमवस्थितः भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्यौचे शङ्खं दद्मो प्रतापवान् सिंहनादं विनद्यौचे शङ्खं दद्मो प्रतापवान् तस्य संजनयन् हर्षं कुरु वृद्धः पितामहः सिंहनादं विनद्यौचे शङ्खं दद्मो प्रतापवान्.